अखण्डमण्डलाकारम् व्याप्तं येन चरा तस्मै श्रीगुरवे नमः तस्मै श्री गुरवे नमः परमहंसः विजयादिभक्तान् कश्चन मम कृते कारणस्य भगवत्यै अर्प्यमाणमद्यस्य कूपीम् आनीतवानासीत् अहं तां स्प्रष्टुमपि न शक्तवान् विजयः अहो श्रीरामकृष्णः सहजतया आनन्दः जायते चेत् स्वयं मदः आगच्छति कारणपानस्य आवश्यकता एव तस्मै न भवति चरणामृतदर्शनेन एव अहं मदं प्राप्नोमि अस्याम् ಯತ್ಕು ಖಾಕ್ಯಕಿ ಖಾಕ್ಯ ನರೇಂದ್ರ ಖಾದನ ವಿಷಯ ಯದೃಕ್ಷಾಲಾಭಸಂತುಷ್ಟಿ ಉತ್ತಮ ಪರಮಹಂಸ ಸಾಧಕ ವಿಶಿಷ್ಟ तथा शक्यते किन्तु मम इदानीन्तनायाम् अवस्थायां ब्राह्मणार्चकेन अर्पितं नैवेद्यं विहाय अन्यत् किमपि खादितुं न शक्नोमि इदानीं सर्वेषां हस्तात् आहारं स्वीकर्तुं न शक्नोमि नरेन्द्रं परन्तु त्वं विशिष्टायामवस्थायामसि अतः केनापि दत्तं त्वं खादितुं शक्नोषि भक्तान् यस्य मनः भगवन्तं प्रति आकृष्टमस्ति सः वराहमांसखादकः चेदपि धन्यः यस्य मनः कामकाञ्चनयोः निवसति सः हविष्यान्नखादकः चेदपि जघन्यः वेदेषु पुराणेषु च शुद्धाहारस्य विषये शुद्धाचारस्य विषये च निरूपणम् अस्ति तेषु यद्यत् न करणीयम् इति उक्तमस्ति तत्तदेव परमपवित्रम् इति तन्त्रेषु उक्तमस्ति अहो कीदृशी अवस्था आगता आसीत् मम मुखं व्यादाय मातः इति आक्रोशामि स्म

खादामि खादामि दीनदयामयि यतः गण्डयोगे अहं जातः यः गण्डयोगे जातः सः मातृखादकः एतद्वारं त्वं खादसि वा

तस्य मुखाय अपि तां कालीं लिम्पामि अम्बखादामि त्वां किन्तु त्वाम् उदरेण स्थापयामि हृदयपद्मे त्वामुपवेश्य पूजयामि मम कालीखादनात् खादनात् कालः यदि कुपितः भवति तर्हि तस्मात् मम का भीतिः काली कृत्वा कालं निवारयामि मम व्याकुलता तादृशी आसीत् महान् पगलः इव एव दृश्ये स्म